हरि ओम माये गृह्णाम्यगरे अग्निगूरा इसपोखाय सुपराजास्तवाय सुवीर्याय मामुदेवताः सचन्ताम् आपां पृष्ठमसि जो निरग्नेः समुद्रमभितः पिन्नवमानम् वर्धमानो महाउ आचापुःकरे दिवो मात्रया बरिम्णा परतसव ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचोभ्येन आवाह साबुध्न्या उपमा अस्य पृष्ठाः सातश्च जोनिम सातश्च विवाह हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीन्द्यामुते माङ्कस्मै देवा यः विखाभिधेम द्रप्सश्च स्कन्द पृथिवीमनुदयामिमं च जोनिमनुयश्च पूर्वः समानं जोनिमनुसञ्चरन्तं द्रप्सञ्जुहोम्यनुसप्ताहोत्राः नमोऽस्तु सर्पेभ्यो जे के च पृथिवीमनु जे अन्तरिक्षे जे दिवितेभ्यः सर्पेभ्यो नमः जा इखवो जातु धानानां जेवा वनस्पतिरनु जेवावटे खुशेरते तेभ्यः सर्पेभ्यो नमः जेवामि रोचने दिवो जेवासूर्यस्य रश्मिखु जेखामप्सु सादस्कृतं तेभ्यः सर्पेभ्यो नमः क्रीडुखवपाजाः परसितिन्न पृथिवीं जाहिराजेवा मवाउ इभेन पृथिवीमनुपरसितिन्द्रूडानोस्तासि विद्या रक्षासस्थापिष्ठैः तावभ्रमास आशूया पतन्त्यनुस्पृशधृखताशोषुचानः तापोगुह्यग्ने जुह्वा पतंगा न सन्दितो विसृजविखवगुल्काः प्रातिस्पाशो विसृजतूर्णितमो भवा पायुर्विशो अस्या आदब्धः जो नो दूरे आघासग्गु सोजो अन्त्यग्ने मा कृष्टे व्यथिरा दधरेखिता उदगने तिष्ठप्रतियातानुख्वन्यामितरां ओखातातिग्महेते जो नो अरातिग्गु समिधान चक्रे नीचातं धक्ष्यत सन्न शुक्कम् ऊर्ध्वो भावपराते विद्याध्यसमादा विक्रेणुखवदैव्यान्यगने अवस्थिरा तनु हि जातु जूनाञ्जामिमजामिं प्रमृणीः शतरोन्न अग्नेष्ट्वा तेजसा सादयामि अग्निर्मूर्धा दिवः काकुत्पत्तिः पृथिव्या अयम् अपाग्मुरेताग्मुसि जिन्वति इन्द्रस्य तवौजसा सादयामि भुवो जदनस्या राजश्च नेता जतरा नियुद्भिः स च से शिवाभिः देवी मूर्धानन्दाधिघे स्वरेखां जिह्वा मग्ने चक्रेखे हव्यावाहम् ध्रुवासि धरुणास्त्रेता विषवा कर्मणा मात्वा समुद्र उद्वधीन्मा सुपर्णोऽभ्यथमाना पृथिवीन्द्रिगुह प्रजापतिष्ट्वा सादयत्वापां पृष्ठे समुद्रस्य मन्न व्यचसवतीं प्रथसव पृथिव्यसि भूरसि भूमिरस्यादितिरसि विषवाधाया विश्वस्य भुवनस्य धर्त्री पृथिवीं जच्छा पृथिवीं दृग्गुह पृथिवीं माहिग्गुंसीः
विश्वस्मै प्राणायापानाय व्यानाय दानाय प्रतिष्ठायै चारित्राय अग्निष्ट्वाभिपातुमश्चात् स्वस्त्याच्छर्दिखा शान्ता मे न तया देवतयाङ्गिरसवध्रुवासीद काण्डात् प्रारोहन्ति परुखाः परुखस्परि एवानो दुर्बे परतनुसहस्रेण शतेन च जाशतेन परतनोऽखिसहस्रेण विरोहसि तस्यास्ते देवीष्टाके विधे महाविखाभयम् जास्ते अग्ने सूर्ये रुचो दिवामा तन्वन्ति रश्मिभिः ताभिर्नो अद्य सर्वाभिरुचे जनाय नस्क्रेधि जावो देवाः सूर्ये रुचो गोख्वश्वे खुजा रुचः इन्द्राग्नीताभिः सर्वाभिरुचन्नो धत्त बृहस्पते विराज्योतिराधारयत् स्वराज्योतिराधारयत प्रजापतिष्ट्वा सादयतु पृष्ठे पृथिव्याज्योतिखमतिम् विश्वस्मै प्राणायापानाय व्यानाय विश्वं ज्योतिर्गच्छ अग्निष्टेऽधिपतिस्तया देवतयाङ्गिरसवध्रुवासीद माधुश्च माधवश्च वासन्ति काव्रेतु अग्नेरन्ताः श्लेखो सीकल्पेतां द्यावा पृथिवी कल्पन्तामाप ओखधयः कल्पन्तामग्नयः परेथां मामज्येष्ठ्याय सव्रताः जे अग्नयः समनसोऽन्तराद्या वा पृथिवी इमे वासन्ति काव्रेतु अभिकल्पमाना इन्द्रमिव देवा अभिसंविशन्तु तया देवतयाङ्गिरसवध्रुवे सीदतम् आखाढासि सहमाना सहस्वारातिः सहस्वप्रेतनायतः सहस्रवीर्जासि सा मा जिन्व मधुबातारेतायते मधुक्षरं ते सिन्धवः माध्वीर्णः सन्तवोखधीः मधुनक्तमुतोखसो मधुमत्पार्थिवग्मुरजः मधुद्योरस्तु नः पिता मधुमान्नो वनस्पतेर्मधुमाौ अस्तु सूर्यः माध्वीर्गावो भवन्तु नः अपाङ्गं भंसीदमत्वा सूर्योभिताप्सिन्माग्निर्वैश्वा नरः अच्छिन्नपतराः प्रजा अनुवीक्षसवानुत्वाद्विया वृष्टिः स च ताम् त्रीन् समुद्रान् समश्रेपत्स्वर्गानपां पतिर्ब्रेखव इष्टकानाम् पुरीखं वसानः सुकृतस्य लोके ततरा गच्छदतरा पूर्वे परेताः महिद्यौः पृथिवी च न इमं जज्ञं मिमिक्षताम् पिप्रेतान्नो भरीमभिः विष्णोः कर्माणि पश्यत जतो व्रतानि पस्पशे इन्द्रस्य जुज्याः शाखा ध्रुवासि धरुणे तो जदने प्रथममेभ्यो जोनिभ्यो अधिजातवेदाः स गायत्र्या त्रिष्टुभानुष्टुभा च देवेभ्यो हव्यं वहतु प्रजानन् इखेराये रमस्वसः सेद्युम्न ऊर्जे अपत्याय सम्राडस्वराडसि सारस्वतौ त्वौत्सौ परावताम् अग्ने जुक्ष्वा हि जेतावाश्वासो देवसाधवः
आरम्भहन्ति मन्यवे जुक्ष्वा हि देवहूतमाउ अश्वाउ अग्ने रथिरिव निहोता पूर्व्यः सदः सम्यक् स्रवन्ति सरितो नधेना अन्तःहृदा मनसा पूयमानाः प्रेतस्या धारा अभिचाकषीमिहिरण्ययोभ्येतसो मध्ये अग्नेः ऋचेत्वा रुचेत्वा भासेत्वा ज्योतिखेत्वा अभूदिदं विश्वस्य भुवनस्य वाजिनमग्नेर्वैश्वानरस्य च अग्निर्ज्योतिखाज्योतिखमां नृकमो वर्चसा वर्चसवान्न सहस्रदा असि सहस्रा तव आदित्यं गर्भं पायसा समान्धि सहस्रस्य प्रतिमां विश्वरूपम् परिवेङ्धिहरसामाभिमग्गुस्थाः शतायुखां क्रेणुहि चीयमानः बातस्य ज्योतिं वरुणस्य नाभिमशवञ्जतन्यानग्गु सादिरस्य मध्ये शेषोन्नदीनाग्मुहरिवध्रिवद्नामग्ने मा हिग्गुंसीः परमेभ्यो मन्न अजसरामेन्दो मारुखाम्भोराण्योमग्निमीडे पूर्वजित्तेन्नामोभिः सा पर्वभिर्ऋतुषः कल्पमानो गाम्मा हिग्गु विराजम् वरुत्रीं त्वष्टुर्वरुणस्य नाभिमविञ्जतन्यानाग्मुराजसाः परस्मात् महिग्गुंसाहस्रीमसुरस्य मायामग्ने माहिग्गुंसीः परमेभ्यो मन्ना जो अग्निरग्नेरध्या जायत शोकात् पृथिव्या उत वा दिवस्परि येन पराजा विश्वकर्मा जजानतमग्ने हेडाः परिते वृणक्तु चतरं देवानामुदगाधनिकञ्चक्षुर्मितरस्य वरुणस्याग्नेः अपराद्या वा पृथिवी अन्तरिक्षगो सूर्य आत्मा जगतस्तस्थुखश्च इमं माहिग्गुंसीर्द्विपादं पाशुग्गु सहस्राक्षो मेधाय चीयमानः मायों पशुं मेधामग्ने जुखस्वते न चिन्वा नस्तन्वो निखीद मयोन्तेषु गृच्छतु जन्द्विखमस्तन्तेषु गृच्छतु इमं माहिग्गुंसीरे कशफं पशुं कनिक्रदं बाजिनं बाजिनेखु गौरमारण्यमनुते दिशामि ते न चिन्वा नस्तन्वो निखीद गौरन्तेषु गृच्छतु जन्द्विखमस्तन्तेषु गृच्छतु इमग्गुं साहस्रग्गुं शतधारमुत्सं वित्स्यमानग्गुं शरीरस्य मध्ये हृतन्दुहानामदितिञ्जनायाग्ने माहिग्गुंसीः परमेभ्यो मन्न गवयमारण्यमनुते दिशामि ते न चिन्वा नस्तन्वो निखीद गवयन्तेषु गृच्छतु जन्द्विखमस्तन्तेषु गृच्छतु इममूर्णायं वरुणस्य नाभिं त्वचं पशूनां द्विपदां चतुःपदाम् त्वष्टुः प्रजानां प्रथमं जनितरमग्ने माहिग्गुंसीः परमेभ्यो मन्न उष्ट्रमारण्यमनुते दिशामि ते न चिन्वा नस्तन्वो निखीद उष्ट्रन्तेषु गृच्छतु जन्द्विखमस्तन्तेषु गृच्छतु आजोश्चग्ने राजानिष्टासो कात्सो अपस्यज्जनितारमग्रे
तेन देवा देवतामग्रामा यंस्तेन रोहमायन्नुपमेऽध्यासः शरभमारण्यमनुते दिशामि तेन चिन्वा नस्तन्वो निखीदा शरभन्तेषु गृच्छतु जन्द्विखमस्तं तेषु गृच्छतु त्वञ्जौष्ठदाशु खोन्द्रेणु हे पाहि शृणुधिगिराः रक्षातो कमुतक्मना अपान्त्वे मनसादयाम्यपान्त्वोद्मन्सादयाम्यपान्त्वा भस्मंसा दयाम्यपान्त्वा ज्योतिषि साधयाम्यपान्त्वा यने साधयाम्यर्णवेत्वा सदने साधयामि समुदरेत्वा सदने साधयामि शरीरेत्वा सदने साधयाम्यपान्त्वा क्षये साधयाम्यपान्त्वा सदिहि साधयाम्यपान्त्वा सदने साधयाम्यपान्त्वा सदस्थे साधयाम्यपान्त्वा जोनौ साधयाम्यपान्त्वा पुरीखे साधयाम्यपान्त्वा पाथसि साधयामि गायत्रे नत्वाच्छन्दसा साधयामितरैष्टुभेन तवाच्छन्दसा साधयामि जागते नत्वाच्छन्दसा साधयाम्यानुष्टुभे नत्वाच्छन्दसा साधयामि पान्ते नत्वाच्छन्दसा साधयामि अयं पुरो भुवस्तस्य प्राणो भौवायनो बसन्तः प्राण यनो गायत्री बसन्ति गायत्र्यै गायतरङ्गायतरा धूपाग्मुषुरूपाग्मुषोस्त्रिव्रेतो रथन्तरं वसिष्ठरेखिः प्रजापतिगृहीतया त्वया प्राणं गृह्णामि प्रजाभ्यः अयं दक्षिणा विश्वकर्मा तस्यामानो वैश्वकर्मणाङ्ग्रीक्ष्मो मानसस्त्रिष्टुब्ग्रैक्ष्मितृष्टुभाः स्वारग्स्वारा दन्तर्जामोऽन्तर्जामात् पञ्चदशः पञ्चदशात् बृहद्भरद्वाज अरेखिः प्रजापतिगृहीतया त्वया मनो गृह्णामि प्रजाभ्यः अयं पश्चाद्विश्वव्याचास्तस्य चक्षुर्वैश्वव्या च सांबरेखाश्चाक्षुक्यो जागति बारेखी जागतिया अरिक्सामामृक्सामात् शुकरात् सप्तादशः सप्तादशाद्वैरूपञ्जामादग्निर्रेखिः प्रजापतिगृहीतया त्वया चक्षुर्गृह्णामि प्रजाभ्यः इदमुत्तरात् स्वस्तस्य शरोत्तरग्गो सौवग्गो शारच्छरौ त्रियानुष्टुप्सा हृदयानुष्टुभ ऐडमैडान्मन्थि मन्थि न एकविग्गुष एकविग्गुषाद्वैराजं विश्वामित्र अरेखिः प्रजापतिगृहीतया त्वया श्रोत्रं गृह्णामि प्रजाभ्यः इयमुपरिमादिस्तस्यै वाङ्मात्या हेमन्तो वाच्याः पङ्क्तिरेहै मन्थि पङ्क्त्यै निधनवन्निधनवत आग्रयणात् त्रीणावत्राय स्त्रिग्गु शौत्रीणावत्राय स्त्रिग्गुषाभ्याग्गुशाकवररै वते विश्वकर्म अरेखिः प्रजापतिगृहीतया त्वया वाचं गृह्णामि प्रजाभ्यो लोकन्ता इन्द्रं मा हरिः ॐ मा ध्रुवक्षितिर्ध्रुवयोनिः।